श्रीनारायणाष्टोत्तरशतनामस्तोत्र नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवरजितनिर्मलाय नारायणाय वरदाय नमो नमस्ते नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभिताय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते नारायणाय विदुराय च माधवाय नारायणाय कमठाय मगीधराय नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजापतये नमस्ते नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोटनाय नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते नारायणाय सुरथाय सुहृच्छिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते नारायणाय मणिश्वासनसंस्थिताय नारायणाय शतवीर्यशताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते
श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णि सात्वतां प्रसीदतां मे भगवान् सतां पतिः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे नवद्या अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनेकजन्मकृतपापचयाद्विमुक्ता नारायणे व्यहितां गतिमाप्नुवन्ति नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवरजितनिर्मलाय नारायणाय वरदाय नमो नमस्ते नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभिताय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते नारायणाय विदुराय च माधवाय नारायणाय कमठाय मगीधराय नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजापतये नमस्ते नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रटोटनाय नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते नारायणाय सुरथाय सुहृच्छिताय
नारायणाय कुशलाय धुरंधराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते नारायणाय निजभृत्य प्रपोषकाय नारायणाय शरणागत पंजराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते नारायणाय मणिश्वासन संस्थिताय नारायणाय शतवीर्य शताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णि सात्वतां प्रसीदतां मे भगवान् सतां पतिः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे नवद्या अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनेकजन्मकृतपापचयाद्विमुक्ता नारायणे व्यहितां गतिमाप्नुवन्ति नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवरजितनिर्मलाय नारायणाय वरदाय नमो नमस्ते नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभिताय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते नारायणाय विदुराय च माधवाय नारायणाय कमठाय मगीधराय
नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजापतये नमस्ते नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रटोटनाय नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते नारायणाय सुरथाय सुहृच्छिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते नारायणाय मणिश्वासनसंस्थिताय नारायणाय शतवीर्यशताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णि सात्वतां प्रसीदतां मे भगवान् सतां पतिः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवद्या अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनेकजन्मकृतपापचयाद् विमुक्ता नारायणे व्यहितां गतिमाप्नुवन्ति नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवरजितनिर्मलाय नारायणाय वरदाय नमो नमस्ते नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभिताय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय
નારાયણાય કરુણાય નમો નમસ્તે. નારાયણાય મુકુટોજ્જવલસોજ્જલાય નારાયણાય મણિનૂપુરભૂષણાય નારાયણાય જ્વલિતાગ્નિશિખપ્રભાય નારાયણાય હરયે ગુરવે નમસ્તે. નારાયણાય દશકંઠવિમર્દનાય નારાયણાય વિનતાત્મજવાહનાય નારાયણાય મણિકૌસ્તુભભૂષણાય નારાયણાય પરમાય નમો નમસ્તે. નારાયણાય વિદુરાય ચ માધવાય નારાયણાય કમઠાય મગીધરાય નારાયણાય ઉરગાધિપમંચકાય નારાયણાય વિરજાપતયે નમસ્તે. નારાયણાય રવિકોટિસમાંબરાય નારાયણાય ચ હરાય મનોહરાય નારાયણાય નિજધર્મ પ્રતિષ્ઠિતાય નારાયણાય ચ મખાય નમો નમસ્તે. નારાયણાય ભવરોગરસાયનાય નારાયણાય શિવચાપપ્રટોટનાય નારાયણાય નિજવાનરજીવનાય નારાયણાય સુભુજાય નમો નમસ્તે. નારાયણાય સુરથાય સુહૃચ્છિતાય નારાયણાય કુશલાય ધુરંધરાય નારાયણાય ગજપાશ વિમોક્ષણાય નારાયણાય જનકાય નમો નમસ્તે. નારાયણાય નિજભૃત્ય પ્રપોષકાય નારાયણાય શરણાગત પંજરાય નારાયણાય પુરુષાય પુરાતનાય નારાયણાય સુપથાય નમો નમસ્તે. નારાયણાય મણિશ્વાસન સંસ્થિતાય નારાયણાય શતવીર્ય શતાનનાય નારાયણાય પવનાય ચ કેશવાય નારાયણાય રવિભાય નમો નમસ્તે. શ્રિયઃ પતિર્યજ્ઞપતિઃ પ્રજાપતિર્ ધિયાં પતિર્લોકપતિર્ધરાપતિઃ પતિર્ગતિશ્ચાન્ધકવૃષ્ણિ સાત્વતાં પ્રસીદતાં મે ભગવાન સતાં પતિઃ. ત્રિભુવન કમનમ તમાલવર્ણમ રવિકરગૌરવરાંબરમ દધાને વપુરલકકુલાવૃતાનનાબ્જમ વિજય સખે રતિરસ્તુ મે નવદ્યા. અષ્ટોત્તરાધિકશતાનિ સુકોમલાની નામાની યે સુકૃતિનઃ સતતં સ્મરન્તિ તેનેક જન્મ કૃત પાપચયાદ વિમુક્તા નારાયણે વ્યહિતાં ગતિમાપ્નુવન્તિ. નારાયણાય સુરમંડનમંડનાય નારાયણાય સકલસ્થિતિકારણાય નારાયણાય ભવભીતિનિવારણાય નારાયણાય પ્રભવાય નમો નમસ્તે. નારાયણાય શતચંદ્રનિભાનનાય નારાયણાય મણિકુંડલધારણાય નારાયણાય નિજભક્તપરાયણાય નારાયણાય સુભગાય નમો નમસ્તે. નારાયણાય સુરલોકપ્રપોષકાય નારાયણાય ખલદુષ્ટવિનાશકાય નારાયણાય દિતિપુત્રવિમર્દનાય નારાયણાય સુલભાય નમો નમસ્તે. નારાયણાય રવિમંડલસંસ્થિતાય નારાયણાય પરમાર્થપ્રદર્શનાય નારાયણાય અતુલાય અતીન્દ્રિયાય નારાયણાય વિરજાય નમો નમસ્તે. નારાયણાય રમણાય રમાવરાય નારાયણાય રસિકાય રસોત્સુકાય નારાયણાય રજોવરજિત નિર્મલાય નારાયણાય વરદાય નમો નમસ્તે. નારાયણાય વરદાય મુરોત્તમાય નારાયણાય અખિલાંતર સંસ્થિતાય નારાયણાય ભયશોકવિવર્જિતાય નારાયણાય પ્રબલાય નમો નમસ્તે.
नारायणाय निगमाय निरंजनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्र विभूषणाय नारायणाय हरये महते नमस्ते वारायणाय कटकांगदभूषणाय नारायणाय मणिकौस्तुभशोभिताय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते नारायणाय विदुराय च माधवाय नारायणाय कमठाय मगीधराय नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजापतये नमस्ते नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रटोटनाय नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते नारायणाय सुरथाय सुहृच्छिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते नारायणाय मणिश्वासनसंस्थिताय नारायणाय शतवीर्यशताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णि सात्वतां प्रसीदतां मे भगवान् सतां पतिः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे नवद्या अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनेकजन्मकृतपापचयाद्विमुक्ता नारायणे व्यहितां गतिमाप्नुवन्ति नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते नारायणाय रविमण्डलसंस्थिताय
नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय नारायणाय विरजाय नमो नमस्ते नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवरजित निर्मलाय नारायणाय वरदाय नमो नमस्ते नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभिताय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते नारायणाय विदुराय च माधवाय नारायणाय कमठाय मगीधराय नारायणाय उरगाधिपमञ्चकाय नारायणाय विरजापतये नमस्ते नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रटोटनाय नारायणाय निजवानरजीवनाय नारायणाय सुभुजाय नमो नमस्ते नारायणाय सुरथाय सुहृच्छिताय नारायणाय कुशलाय धुरन्धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते नारायणाय मणिश्वासनसंस्थिताय नारायणाय शतवीर्यशताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णि सात्वतां प्रसीदतां मे भगवान् सतां पतिः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे नवद्या अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ति तेनेकजन्मकृतपापचयाद्विमुक्ता नारायणे व्यहितां गतिमाप्नुवन्ति।